कृष्णाय वासुदेवाय परमात्मने प्रणतक्लेशनाथाय नमो नमः। पवित्रं ते वितातं ब्रह्मणस्पतितः पुनः कथ्यते श्रुतांसः अतप्ततनुः अतप्ततनुः एवं विधेन अग्नितन तप्ततनुः अर्थात् असन्तप्त शरीरः। अत्र अतप्त इत्यनेन प्रगतिभूत तपश्शब्देन दाह एव उच्यते, न चान्द्रायणादिकम् इत्यादिकम् उक्तं तदनुभवानात्। श्रुतासः इत्यस्य सम्बन्धित्वेन निर्देशाच्च श्रुतासः इति वर्तते। श्रुतासः इत्यस्य अर्थः कः? श्रुतासः इत्यस्य अर्थः पाकङ्गताः इत्यर्थः। श्रापाके इति धातुः। श्रापाके इत्यत्र श्रुतं पाके इति सूत्रेण विकारः निपातः भवति। अतः श्रापाके इति धातुः श्रु इति आगच्छति। अतः श्रुतासः इति रूपं सिद्ध्यति। श्रुतासः इत्यस्य पक्ताः इत्यर्थः। सम्यक् पक्ताः, दाहङ्गताः, दाहविशिष्टाः इत्यर्थः। अत एव आमः, आमः इत्यस्य अदग्धपातकः इत्यर्थः। अपक्ताः इत्यर्थः, अदग्धपातकः। तत् नाश्नुते, तत् न अश्नुते। तत् नाम किं? श्रुतास इद्वहं तत् समाश्नुते इति वर्तते। तत् न समश्नुते इति वर्तते। तत् इत्यस्य मोक्षसुखविशेषम् अथवा तत्शब्दवाच्यं विष्णुं वा विष्णुः इत्यर्थः अथवा मोक्षः इत्यर्थः। तत् न अश्नुते, मोक्षं नैव प्राप्नोति अथवा विष्णुं नैव प्राप्नोति इत्यर्थः। तत् इति तत्शब्दस्य विष्णुवाचकत्वञ्च विष्णुवाचकत्वमपि वर्तते। तदिति वा एतस्य महतो भूतस्य नाम भवति इति श्रुतौ तत्र एतस्य महतः भूतस्य ततिति वा नाम भवति इति श्रुतौ एव उक्तम्। महतः भूतस्य इति। एवं चेत् महद्भूतं किं? महद्भूतं विष्णुरेव। एको विष्णुर्महद्भूतम् इत्यत्र महद्भूतं एकः विष्णुः इति सुस्पष्टमुक्तम्। एवञ्च महद्भूतं नाम विष्णुः, महद्भूतस्य विष्णोः ततिति वा नाम भवति, तत् इति नाम वर्तते। एवञ्च न तदश्नुते इत्यस्य तत् मोक्षं सुखविशेषम् अथवा विष्णुं नाश्नुते, न प्राप्नोति इत्यर्थः। श्रुतासः वह्नितप्तेन चक्रेण तप्ताः, न केवलम् एकवारं तप्ताः किन्तु वहन्तः इत्यर्थः। गोपीचन्दनादिना नित्यं वहन्त एव तत् मोक्षरूपं सुखं विष्णुं वा समाशत, तत्तत्समाशत इति वर्तते। तत् तत् समाशत, मोक्षरूपं सुखं विष्णुं वा समाशत, प्राप्नुवन्ति इत्यर्थः। एवञ्च श्रुतेः अर्थः कः इदानीम् इति चेत् श्रुतिः श्रुतिः कथं वर्तते? पवित्रं ते वितातं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः अतप्ततनुः न तदश्नु श्रुतास इत्यहं तत्तत्समाधः इति पूर्णमन्त्रः एवं वर्तते। तत्र अस्य अर्थः पुनः अत्यन्तं समीचीनतया उक्तं। हे ब्रह्मणस्पते चतुर्मुखस्यापि स्वामी पालका, हे विष्णो प्रभुः त्वं
विश्वतः सर्वेषां गात्राणि पर्येषि व्याप्नोषि अर्थात सर्वेषु शरीरेषु जीवान्तर्यामि रूपेण भवान् वर्तते त्वं वर्तते इत्यर्थः। अतः पवित्रं ते हे ब्रह्मणस्पते त्वं प्रभुः विश्वतः गात्राणि पर्येषि इत्यन्वयः। अनन्तरं ते पवित्रं नाम ते सुदर्शनचक्रं यद्वर्तते तदपि पवित्रं विततम् इति उक्तं। विततम् इत्यस्य पवित्रम् इत्यस्य च बहवः अर्थाः अत्र प्रतिपादिताः। एवञ्च तत्र पवित्रं नाम सुदर्शनचक्रम् इत्येव अर्थः। तत् विष्णुभक्तेषु विततम् अर्थात् ते पवित्रम् अर्थात् तव हस्ते यत् सुदर्शनचक्रं वर्तते तच्चक्रं विततं सर्वत्र जगति व्याप्तम् इति एकः अर्थः। विततम् इत्यस्य विशिष्टेषु विष्णुभक्तेषु विशिष्टाः के विष्णुभक्ताः विष्णुभक्तेषु ततं व्याप्तम् अर्थात् सज्जनानां रक्षकत्वेन सुदर्शनचक्रं विष्णुभक्तेषु तिष्ठति इत्यर्थः। अशिष्टेषु अभक्तेषु न तिष्ठति। एवञ्च पवित्रं ते वितातं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः इत्यस्य अर्थः कथितः। अतप्ततनोर्नतधामो अश्नुते इति वर्तते। अस्य अर्थः उक्तः। अतप्ततनुः अर्थात् असन्तप्तशरीरः अर्थात् एवं विधेन अग्नितप्तेन चक्रेण एवं विधेन भगवद्हस्तगतेन सुदर्शनचक्रेण अग्नितप्तेन चक्रेण अतप्ततनुः यः असन्तप्तशरीरः यः शङ्खचक्रादिकं न स्वीकरोति सः अतप्ततनुः भवति। असन्तप्तशरीरः ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषु विश्वतः अतप्ततनोर्न तदामो अश्नुते इति वर्तते। न तत् आमः इति पदच्छेदः। न तदामो न तत् आमः अश्नुते सः आमः अदग्धपातकः भवति। श्रुतासः अते उच्यते अतप्ततनुः अतत् आमः अतप्ततनुः न तदामः इति वर्तते। आमः इत्यस्य अर्थः कः? आमः नाम अदग्धपातकः। यः तप्ततनुः भवति सः दग्धपातकः भवति। यः अतप्ततनुः भवति सः आमः भवति। आमः इत्यस्य अपक्तः इत्यर्थः। अदग्धपातकः इत्यर्थः। सः आमः न तदश्नुते तत् न अश्नुते। तत् नाम विष्णुः अथवा मोक्षे सुखविशेषं न अश्नुते। हुतासः इति उक्तम्। हुतासः इत्यस्य अर्थः कः? तदुक्तम्। हुतासः इत्यस्य अर्थः सुपाके इति श्रापाके इति धातुः। अतः श्रुतासः इत्यस्य सम्यक् पक्ताः दाहङ्गताः इत्यर्थः। हुतासः अतप्ततनुः आमः भवति अतः न तदश्नुते। विष्णुलोकम् अथवा मोक्षे सुखविशेषं वा न प्राप्नोति। हुतासः यः पक्तो भवति सम्यक् पाकङ्गतः अर्थात् वह्नितप्तेन शस्त्रेण हस्ताः इत्यर्थः। हुतासः इत्यर्थः न केवलं एकवारं दत्ताः किन्तु वहन्तः इति। हुतासः
इत् वहन्तः इद्वहन्तः तत्समाशत इति उच्यते। कृतासः वह्नितप्तेन चक्रेण तप्ताः न केवलम् एकवारं तप्ताः किन्तु वहन्तः वहन्तः इत् वहन्तः इत् इत्यस्य गोपीचन्दनादिना नित्यं वहन्त एव तत् मोक्षरूपं सुखं विष्णुं वा समासत तत्तात् प्राप्नुवन्ति इत्यर्थः। एवञ्च अस्याः स्तुतेः अर्थः सम्यक् प्रतिपादितः। अनन्तरं किमुच्यते? ननु नेयं श्रुतिः तत्र मानम् अस्माभिः येनां श्रुतिं स्वीकृत्य एतादृशम् अर्थं वयम् उपवर्णितवन्तः। परन्तु केचन एवं वदन्ति अयि भोः अस्य मन्त्रस्य नायमर्थः अयम् अर्थः नास्ति। ननु नेयं श्रुतिः तत्र मानम् इयं श्रुतिः सप्तमूलाधारणविषये प्रमाणं भवितुं नार्हति। कुतः? अस्माभिः तत्र अर्थस्तु प्रदर्शितः किल। एवञ्च पवित्रन्ते वितादं ब्रह्मणस्पत इति मन्त्रं यदि स्वीक्रियते तर्हि अनेन मन्त्रेण अस्माकं ज्ञायते अस्माभिः तप्तशङ्खचक्रादीनां धारणं करणीयम् इति ज्ञायते किल इति चेत् अत एव उक्तं ननु नेयं श्रुतिः तत्र मानम् इयं श्रुतिः तथा तप्तशङ्खचक्रादिकं धारणीयम् इति न वदति। अर्थान्तरपरत्वात् अस्याः श्रुतेः अर्थान्तरः वर्तते। कः अर्थः एवं चेत् इति चेत् हे ब्रह्मणस्पते चतुर्मुखस्य पते चतुर्मुखस्य पतिः विष्णुः चतुर्मुखपते हे विष्णो प्रभूतं विश्वतः गात्राणि परिगृह्य विश्वतः विश्वेषां गात्राणि पर्येषु प्राप्नोति। सर्वेषां शरीरेषु भवान् वर्तते। तादृशस्य ते पवित्रं परिशुद्धं विततं विस्तृतं तत्प्रसिद्धं मोक्षरूपं सुखम् असक्तदं सप्तं तपः भावेनिष्ठं तद्गृहीता तनुः यस्य सः अर्थात् सप्तं तपः तनुः यस्य सः ततोक्तः नामः इत्यर्थः उपलभ्यते अस्माकं। क्षीणपातकः पुमान् एवञ्च पातकविहीनः भवेत्। क्षीणपातकः पुमान् तत् मोक्षरूपं सुखं न अस्ति। सुतास इद्वहं तत् समासत इति वर्तते। इति वहन्त एव एवं प्रकारेण वहन्त एव आचरन्त एव श्रुतासः प्रक्षीणपापाः तत् प्राप्नुवन्ति। समाशत तत्समाशत इत्यस्य तत् नाम मोक्षं मोक्षं प्राप्नुवन्ति अर्थः। एवञ्च अयमर्थः स्वीकरणीयः। एवञ्च सप्तशङ्खचक्राणां भुजमूलयोः धारणे इयं श्रुतिः प्रमाणम् इति कथमुच्यते इति अत्र आशङ्का प्रवर्तिता। अथवा एवमर्थः ब्रह्मणस्पते ब्रह्मणः अन्नस्य ब्रह्मापि अन्नमेव किल। अतः ब्रह्मणः अन्नस्य इत्यस्य अर्थः कः? ओषधिवनस्पतिलक्षणस्य अन्नस्य अन्न इत्यस्य केवलं तण्डुलपाकानन्तरं यत् सिद्ध्यते तदेव अन्नम् इति तदेव स्वीकरणीयम् इति नार्थः। किन्तु अन्नस्य इत्यस्य ओषधिवनस्पतिलक्षणस्य अन्नस्य पते सोमामिन् हे सोमा अतः हे सोमा ओषधीनां राजा इति वर्तते।
सर्वेषाम् औषधीनां सोमः देवराजः सोम सः औषधीनां राजा वर्तते तदर्थं तत्पावनार्थं हि पावनार्थम् इदं तथा पवित्रं विततं विस्तृतम् इति अस्य अर्थः। प्रभुर्गात्राणि पर्येषु विस्तृतः इति वर्तते एव। अनेन पवनेन तव स्वरूप तिरोधायक जिगीषादि अपगमेन प्रभुः त्वं गात्राणि पुरूरव गात्राणि स्वरूपाणि सन्तः सर्वतः इति येषि प्राप्नोति इत्यर्थः। ततः अतप्ततमुः न तदामो अश्नुते इति वर्तते। कपालीश्वर्ये इति धातुः समानसंस्कारेण अनाविर्भूत ईश्वरतनुः पवनसंस्कारेण आविर्भूत ईश्वरतनुः संस्कारेण अनन्तरं आमः सन् तत् होमसाधनत्वं न अश्नुते इति तत्र व्याख्यानं करणीयं भवति। आमस्य होमसाधनत्वम् इति निषिद्धम्। अतः न मय्यां मम पश्यसि इति सुतासः विद्वन्तः तत्समास वयमपि सुतासः सोमस्य पवनादिसंस्कारेणैव संस्कृताः वहन्तः यज्ञकर्म निर्वपणे वहन्तः तत् होमसाधनत्वं समाशत प्राप्नुवाम इत्यर्थः। एवञ्च अस्य अर्थः कः इत्यादिकम् अत्र सम्यगेव निरूपितं वर्तते। एवञ्च तत्र श्रुतीनां कृते तत्र पुनः पुनः श्रुतीनां पुनः अस्माभिः अर्थः उपवर्णितः। बहुषु स्थलेषु विभिन्नतया अस्य अर्थः उपवर्णितः, परन्तु तत्र ऋषयः किं कृतवन्तः, ब्रह्मदेव वैश्वदेव ब्रह्मयज्ञकाले एव एतत् सर्वं विचार्य यदि तत्र अशक्तिर्भवति तदेव उच्यते। अतः एवञ्च अस्याः श्रुतेः कः अर्थः भवति इत्यादिकम् उक्तम्। अपि च पुनः तत्र किञ्चित् कार्यं अतः तस्य अन्यार्थश्च एवं वर्तते इति उपवर्णितः। स तु अर्थः इदानीं कथमस्ति इति पुनः अस्माभिः द्रष्टव्यं भवति इत्युक्त्वा ओम स्वस्ति हरये नमः।